राम राम। मङ्गलं वदामः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयम्। तृतीयाध्यायस्य चतुर्थपादस्य आदितः वयमद्य पठामः। अहं विहान् अनुवदतु, अहं पाठयामि। धातुसम्बन्धे प्रत्ययाः धातुसम्बन्धे प्रत्ययाः धातुसम्बन्धे प्रत्ययाः क्रियासमभिहारे क्रियासमभिहारे लोट् लोटो हिस्वौ लोट् लोटो हिस्वौ लोट् लोटो हिस्वौ वाच तद्ध्वमोः वाचतध्वमोः समुच्चये समुच्चये अन्यतरस्याम् अन्यतरस्याम् समुच्चयेऽन्यतरस्याम् यथा विध्यनुप्रयोगः यथा विध्यनुप्रयोगः पूर्वस्मिन् यथा विध्यनुप्रयोगः पूर्वस्मिन् यथा विध्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य समुच्चये सामान्यवचनस्य छन्दसि लुङ्लङ्लिटः छन्दसि लुङ्लङ्लिटः लिङर्थे लेट् उपसंवादाशङ्कयोश्च तुमर्थे सेसेन सेकसेन अध्ययन कध्यैकध्यैन शध्यैषध्यैन तवैतवेङ्तवेनः तवैतवेङ्तवेनः तुमर्थे सेसेन क्सेकसेन तुमर्थे सेसेन सेक्सेन तत्र इतोपि एकः नकारः अस्ति, पश्यतु। तुमर्थे सेसेन क्सेकसेन तुमर्थे सेसेन क्सेकसेन
तुमर्थे सेन सेकसेन अध्यै अध्यैन कध्यै कध्यैन अध्ययन कध्ययन अध्ययन कध्ययन शैषध्यैन तवै तवें तवेनः शध्ययन तवें तवेनः शध्ययन तवै तवें तव तवेनः तवै तवें तवेनः तवें तवेनः प्रयैरोहिष्यै प्रयैरोहिष्यै अव्यथिष्यै अव्यथिष्यै प्रयैरोहिष्यै अव्यथिष्यै अव्यथिष्यै दृशे दृशे विख्ये च दृशे विख्ये च शकिनमुल्कमुलौ शकिनमुल्कमुलौ ईश्वरे तोऽसुन्कसुनौ ईश्वरे तो कृत्यार्थे तवैकेन केन्यत्वनः कृत्यार्थे तवैकेन्यत्वनः कृत्यार्थे तवैकेन्यत्वनः अवचक्षे च अवचक्षे च आवलक्ष्णे भावलक्षणे हेण कृञ्वदिचरि स्थेन् क्रीवदिचरि हुतमिजनिभ्योस्तोऽसुन् हुतमिजनिभ्यस्तोऽसुन् भावलक्षणे स्थेण कृञ् भावलक्षणे स्थेन् वदिचरि हुतमिजनिभ्यस्तोऽसुन् वदिचरिहुतमिजनिभ्यस्तोऽसुन् त्रिपितृदोः कसुन् सृपितृदोः कसुन् अलङ्खल्वोः प्रतिषेधयोः अलङ्खल्वोः प्रतिषेधयोः प्राचाङ्क्त्वा प्राचाङ्क्त्वा उदीचामाङो व्यतिहारे उदीचामाङो व्यतिहारे परावरयोगे च परावरयोगे च समानकर्तृकयोः पूर्वकाले समानकर्तृकयोः पूर्वकाले आभीक्ष्ण्येन मुल्च आभीक्ष्ण्येन मुञ्च न यद्यनाकाङ्क्षे न यद्यनाकाङ्क्षे विभाषाग्रे प्रथमपूर्वेषु विभाषाग्रे प्रथमपूर्वेषु कर्मण्याक्रोशे कृञः खमुञ् कर्मण्याक्रोशे क्रियः खमुञ् पादुमिणमुल् स्वादुमिनमुल्
स्वादुमिणमुल् अन्यथैवं कथमित्थं सु अन्यथैवं कथमित्थंसु अन्यथैवं कथमित्थंसु अन्यथैवं कथमित्थं सु अन्यथैवं कथमित्थंसु अन्यथैवं कथमित्थंसु सिद्धाप्रयोगश्चेत् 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 यथा तथयोः यथा यथा तथयोः यथा तथयोः असूया प्रतिवचने असूया प्रतिवचने असूया प्रतिवचने यथा तथयोरसूयाने यथा तथयोरसूया प्रतिवचने यथा तथयोरसूया प्रतिवचने कर्मणि दृशिविदोः साकल्ये कर्मणि दृशिविदोः साकल्ये कर्मणि दृशिविदोः साकल्ये यावत्पिण्डजीवोः यावति विन्दजीवोः यावति विन्दजीवोः इतोपि एकवारं पाठयामि यावति विन्दजीवोः यावति विन्दजीवोः यावति विन्दजीवोः चर्मोदरयोः पूरेः चर्मोदरयोः पूरेः चर्मोदरयोः पूरेः वर्षप्रमाण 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 ऊलोपश्चान्यतरस्याम् ऊलोपश्चास्यान्यतरस्याम् ऊलोपश्चास्यान्यतरस्याम् वर्षप्रमाण ऊलोपश्चास्यान्यतरस्याम् वर्षप्रमाण ऊलोपश्चास्यान्यतरस्याम् वर्षप्रमाण ऊलोपश्चास्यान्यतरस्याम् चेलेक्नोपेः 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 निमूलसमूलयोः कषः निमूलसमूलयोः कषः निमूलसमूलयोः कषः शुष्कचूर्णरूक्षेषु पिशः शुष्कचूर्णरूक्षेषु पिशः शुष्कचूर्णरूक्षेषु पिशः समूलकृतजीवेषु समूलाकृतजीवेषु समूलाकृतजीवेषु हन्कृङ्ग्रहः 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 समूलाकृतजीवेषु हन्कृङ्ग्रहः समूलाकृतजीवेषु हन्कृङ्ग्रहः समूलाकृतजीवेषु हन्कृङ्ग्रहः करणे हनः करणे हनः करणे हनः स्नेहने पिशः स्नेहने पिशः स्नेहने पिशः हस्ते वर्तिग्रहोः हस्ते वर्तिग्रहोः हस्ते वर्तिग्रहोः स्वे पुषः स्वे पुषः स्वे पुषः अधिकरणे बन्धः अधिकरणे बन्धः अधिकरणे बन्धः संज्ञायाम् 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 कर्त्रोर्जीवपुरुषयोः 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 न शिवहोः न शिवहोः न शिवहोः
जीवपुरुषयोर्न शिवहोः कर्त्रोर्जीवपुरुषयोर्न शिवहोः कर्त्रोर्जीवपुरुषयोर्न शिवहोः ऊर्ध्वेषु शिपूरोः ऊर्ध्वेषु शिपूरोः ऊर्ध्वेषु शिपूरोः उपमाने कर्मणि च उपमाने कर्मणि च उपमाने कर्मणि च कषादिषु यथा विध्यनुप्रयोगः कषादिषु यथा विध्यनुप्रयोगः कषादिषु यथा विध्यनुप्रयोगः उपदंशस्तृतीयायाम् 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 हिंसार्थानां च हिंसार्थानां च हिंसार्थानां च समकाणाम् समानकर्मकाणां समानकर्मकाणां हिंसार्थानां च समानकर्मकाणाम् हिंसार्थानां च समानकर्मकाणां हिंसार्थानां च समानकर्मकाणां सप्तम्याञ्चोपपीडरुधकर्षः सप्तम्याञ्चोपपीडरुधकर्षः सप्तम्यां चोपपीडरुधकर्षः समासक्तौ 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 प्रमाणे च प्रमाणे च अपादाने परीप्सायाम् अपादाने परीप्सायाम् अपादाने परीप्सायाम् द्वितीयायाञ्च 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 वाङ्गे ध्रुवे स्वाङ्गे ध्रुवे स्वाङ्गे ध्रुवे परिक्लिश्यमाने च परिक्लिश्यमाने च परिक्लिश्यमाने च विशिपतिपदिस्कन्दाम् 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 व्याप्यमाना सेव्यमानयोः व्याप्यमाना सेव्यमानयोः व्याप्यमाना सेव्यमानयोः सम्यक् व्याप्यमाना सेव्यमानयोः व्याप्यमाना सेव्यमानयोः व्याप्यमाना सेव्यमानयोः विशिपतिपदिस्कन्दां व्याप्यमाना सेव्यमानयोः विशिपतिपदिस्कन्दां व्याप्यमाना सेव्यमानयोः विशिपतिपदिस्कन्दां व्याप्यमाना सेव्यमानयोः अस्यति त्रिशोः कृञ अस्यति त्रिशोः अस्यति तृषोः अस्यति तृषोः क्रियान्तरे कालेषु क्रियान्तरे कालेषु क्रियान्तरे कालेषु अस्यति त्रिशोः क्रियान्तरे कालेषु अस्यति तृषोः क्रियान्तरे कालेषु अस्यति तृषोः क्रियान्तरे कालेषु नाम्न्यादिशिग्रहोः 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 अव्यये यथाभिप्रेताख्याने अव्यये यथाभिप्रेताख्याने अव्यये यथाभिप्रेताख्याने कृञः क्त्वाणमुलौ क्रियः त्वाणमुलौ क्रियः त्वाणमुलौ अव्यये
विप्रेताख्याने कृञः क्त्वाणमुलौ अव्यये यथाभिप्रेताख्याने क्रियक्त्वाणमुलौ अव्यये यथाभिप्रेताख्याने क्रियक्त्वाणमुलौ तिर्यच्यपवर्गे तिर्यच्यपवर्गे अद्य अत्र पाठं समापयामः अभ्यासकक्ष्याम् अनुवर्तयामः इदानीं तृतीयाध्यायस्य तृतीयपादस्य एकतमसूत्रात् अभ्यासः भविष्यति 101 टु अभ्यासः भविष्यति इतः इच्छा इत्यतः अभ्यासः सुब्बलक्ष्मी भगिनी भगिनी वद इच्छा इत्यतः इच्छा अप्रत्ययात् गुरोश्च हलः षिद्बिधादिभ्योऽङ् शिद्भिदादिभ्योङ् षिद्बिदादिभ्योऽङ् शिद्धि महाप्राणः षिद्बिद् शिद्भिदादिभ्योङ् षिद्भिदादिभ्योऽङ् सम्यक् वा भगिनि आम् चिन्तिपूजिकथिकुम्भिचर्चश्च आतश्चोपसर्गे न्यासश्रन्थो युच् रोगाख्यायां ण्विल्बहुलं संज्ञायां विभाषाख्यानपरिप्रश्नयोरीच पर्यायार्हर्णोत्पत्तिषु ण्वुच् आक्रोशे नञ्यनिः कृत्यल्युटो बहुलं नपुंसके भावेक्तः ल्युच्च कर्मणि च येन संस्पर्शात् कर्तुः शरीरसुखं करणाधिकरणयोश्च पुंसि संज्ञायां गः प्रायेण गोचरसञ्चरवः व्यजापणनिगमाश्च अवेतृस्त्रोर्घै हलश्च अध्याय अलम् धन्यवादः इदानीं जानकी जयराम राजाराम भगिनी नमस्ते भगिनि नमस्ते अग्रे हलश्च अध्यायन्यायोद्यावसंहाराश्च उदङ्को मुदके सम्यक् जालमानायः खनोघ च ईशदुःसुषु कृच्छ्रार्थयषु खल् इतोपि एकवारं भगिनि ईषद्दुःसुषु ईषदुःसुषु ईषद्दुःसुषु ईषदुःसुषु कृच्छ्रार्थेषु खल् कर्तृकर्मणोश्च भूक्रियोः आतो युच् छन्दसि गत्यर्थेभ्यः अन्येभ्योऽपि दृश्यते वर्तमानसामीप्ये वर्तमानवद्वा आशंसायां भूतवच्च क्षिप्रवचने लृट् आशंसावचने लिङ् नानध्यतनवत्क्रिया प्रबन्ध सामीप्य योः भविष्यति क्रिया प्रबन्ध सामीप्ययोः भविष्यति मर्यादावचने वरस्मिन् कालविभागे चानहोरात्राणां परस्मिन् विभाषा लिङ्निमित्ते लृङ् क्रियातिपत्तौ भूते च अलम् सम्यक् उक्तम् धन्यवादः इदानीम् अस्तु अग्रे त्रिपुरसुन्दरी भगिनी हरि ओम्
श्रूयते वा? हा, श्रूयते किल? आम् कुतः? इदानीम् अत्र वोताप्योः इत्यतः। ओथा ओ किञ्चित् बृहत् कर्तुं शक्यते वा? हा, पश्यतु इदानीं दृश्यते वा? इदानीं दृश्यते। वोताप्योः गर्हायां लडपिजात्वो विभाषा लडपिजात्वोः गर्हायां लडपिजात्वोः पिजात्वोः विभाषा कथमिलिङ् च किं वृत्ते लिङ् लिटौ ऋटौ क्लिप्त्यमर्षयोरङ्गिं वृत्तेऽपि अकिं वृत्तेऽपि अनवक्लिप्त्य इतोपि भगिनि अनवक्लिप्त्यमर्षयोरकिं वृत्तेऽपि अनवक्लिप्त अमर्षयो अकृन् क्लिप्त्यमर्षयोः अनवक्लिप्त अमर्षयोः किं वृत्तेऽपि। इतोपि एकवारं तत्र अमर्षयोः इति मास्तु, क्लिप्त्यमर्षयोः इति। अनवक्लिप्त्यमर्षयोरङ् वृत्तेऽपि किङ्किलास्त्यर्थेषु लृट् जातु यदोर्लिङ् यच्च यत्रयोः गर्हायां च चित्रीकरणे च शेषे लृडयदौ उत्ताप्योः समर्थयोर्लिङ् कामप्रवेदेन कच्चित्ति संभावनेलमिति चेत् सिद्धा प्रयोगे विभाषा घातौ संभावनवचने यदि हेतुमथोर्लिङ् इच्छार्थेषु लिङ् लोटौ समानकर्तृकेषु तुमन् लिङ् च इच्छार्थेभ्यो विभाषा वर्तमाने। अलं भगिनी सम्यक्। धन्यवादः। राघवेन्द्रराव महोदयः। राम राम राम। समानकर्तृकेषु तुमन्। आम्, इतः विधिनिमन्त्रणामन्त्रणम्। विधिनिमन्त्रणामन्त्रणाधीष्ट सम्प्रश्न प्रार्थनेषु लिङ् लोट् भगिनी अलं भगिनी इदानीम् अग्रे राघवेन्द्र महोदयः। धन्यवादः। विधिनिमन्त्रणामन्त्रणाधीष्ट सम्प्रश्न प्रार्थनेषु लिङ् लोट् च प्रैषाति सर्गप्राप्तकालेषु कृत्याश्च। अत्र प्रैषाति सर्गप्राप्तकालेषु कृत्याश्च लिङ्चोर्ध्वमौहूर्तिके स्मे लोट् अधीष्टे च कालसमयवेलासु तुमुन् लिङ् यदि अर्हे कृत्यतृचश्च आवश्यकाधमर्ण्ययोर्निनिः कृत्याश्च शकिलिङ् च आशिषिलिङ् लोटौ तिक्तौ च संज्ञायां माङ्गिलुङ् स्मोत्तरे लङ् च उणादयो इङो निवास व्यधजपो उणादय इङो निवास व्यधजपोरपघन उणादयो इङो निवास व्यधजपोरपघन इच्छाहलश्च वोताप्योर्
विधिषोडश इति पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः। सम्यक् महोदय। श्यामला भगिनी पुनः आदितः इत्युक्तौ 101। नमस्ते नमस्ते महोदय। नमस्ते। इच्छा अप्रत्ययात् गुरोश्च हलः शिद्भिदादिभ्यो चिन्ता पूजिका चिन्ति पूजिक तिकुम्बिक चर्चश्च आतश्चोपसर्गे न्यासं श्रन्त्यो युच् न्यासश्रन्थो युच् न्यासश्रन्तो युच् रोगाख्यायां नुल् बहुलं संज्ञायां विभाषाख्यान परिप्रश्नयोरिञ्च पर्यायार् हर्णोत्पत्तिषु नुच् नुच् आक्रोशे नय्यनिः कृत्य ल्युटो बहुलं नपुंसके भावेक्तः ल्युट् कर्मणि च येन संस्पर्शात् कर्तृशरीरसुखं कर्तुशरीरसुखं करणादिकरणयोश्च पुंसि संज्ञायां प्रायेण गोचर संचर वज्रव्यापणि निगमाश्च अवेतृस्त्रोर्खै। सम्यक्। अलं भगिनी अग्रे। धन्यवादः। शान्ति भगिनी। नमस्कार भगिनी। नमस्ते। हलश्च अध्यायन्यायोद्याव संहारधारावायाश्च उदङ्को नुदके जालमानायः खनोघ्च ईषुदुःसुषु कृच्छ्रार्तेषु खल् कर्तृकर्मणोश्च भूकृङोः आतो युच् छन्दसि गत्यर्थेभ्यः अन्येभ्योऽपि दृश्यते वर्तमान सामीप्ये वर्तमानवद्वा आशंसायां भूतवच्च क्षिप्रवचने लृट् आशंसावचने लिङ् नानद्यतनवत् क्रियाप्रबन्ध सामीप्ययोः भविष्यति मर्यादा वचने वरस्मिन् कालविभागे चानहोरात्राणां परस्मिन् विभाषा लिङ् निमित्ते लृङ् क्रियातिपत्तौ भूते च ओताप्यो भूते च। अस्तु अलं भगिनी। ओके धन्यवादः भगिनी। चैत्रा भगिनी। नमस्कारः भगिनी। ओताप्योः गर्हायां लडपि जात्वोः विभाषा कथमिलिङ् च किं वृत्तेर्लिङ् ऋटौ अनवक्लृप्त्यमर्षयोर्किं वृत्तेऽपि अनवक्लृप्त्यमर्षयोरकिं वृत्तेऽपि किं किलास्त्यर्थेषु लृट् जातु यदोर्लिङ् यच्च यत्रयोः गर्हायाञ्च चित्रीकरणे च शेषे लृडयदौ उताप्योः समर्थयोर्लिङ् कामप्रवेदने कच्चिति संभावने लमिति चेत् सिद्धा प्रयोगे
विभाषा धातौ संभावनवचने यदि हेतुहेतुमतोर्लिङ् इच्छार्थेषु लिङ् लोटौ समानकर्तृकेषु तुमुन् लिङ् च इच्छार्थेभ्यो विभाषा वर्तमाने। अस्तु अस्तु भगिनि। इदानीम् उमामहेश्वर महोदयः। नमस्ते महोदय, श्रूयते वा सम्यक्? श्रूयते। ओम श्री गुरुभ्यो नमः। विधि निमन्त्रणामन्त्रणादीष्ट सम्प्रश्न प्रार्थनेषु लिङ् लोट् च प्रैषादि सर्ग प्राप्त कालेषु कृच्छाच्च लिङ् चोद्गमौ भूतिके स्मे लोट् अधीष्टे च काल समय वेलासु तुमुन् लिङ् यदि अर्हे पृच्छत् आवश्यकागमन्योर्निधिः पृच्छाच्च शकिलिं च आशिशिलिं लोटौ तिक्तौ च संज्ञायां माङ्गिलं स्मोत्तरे लञ्च गुणादयज्ञो निवास वेदजपोत् अपगन इच्छा हलच्च वोदाप्योर्विधि विधि षोडश विधि षोडश इति पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयपादः। महोदय धन्यवादः महोदय। अपराजिता आदितः पुनः इच्छा इत्यतः। अस्तु। इच्छा अप्रत्ययात् गुरोश्च हलः शिद्भिदादिभ्यों चिन्तिपूजिकथिकुम्बिचर्चश्च आतश्चोपसर्गे न्यासश्रन्थो युच् रोगाख्यायां बुल्बहुलं संज्ञायां विभाषाख्यानपरिप्रश्नयोरिञ्च पर्यायार्हणोत्पत्तिषुण्बुच् पर्यायार्हणोत्पत्तिषुण्वुच् आक्रोशो नञ्ञनिः आक्रोशे नञ्ञनिः कृत्यल्युटो बहुलं नपुंसके भावेक्तः ल्युच्च कर्मणि च येन संस्पर्शात् कर्तुशरीरसुखं करणाधिकरणयोश्च पुंसि संज्ञायाङ्घः प्रायेण गोचरसञ्चरवहव्रजव्यजापणनिगमाश्च अवेतृस्त्रोर्घञ् सम्यक् अलम् अलम् धन्यवादाः। इदानीं पद्मावती भगिनी। हलश्च अध्यायनायोद्यावसंहाराधारवायाश्च उदङ्कोनुदके जलमानयः जालमानायः कनोघ च ईषदुःसुषु कृच्छ्रार्थेषु खल् कर्तृकर्मणोश्च भूकृयोः आतो युच् छन्दसि गत्यर्थेभ्यः अन्येभ्योऽपि दृश्यते वर्तमानसामीप्ये वर्तमानवद्वा आसंसायां भूतवच्च क्षिप्रवचने लृट्
क्षिप्रवचने ऋट् क्षिप्रवचने लुट् आशंसा ऋट् क्षिप्रवचने ऋट् सम्यक् आशंसावचने लिन् नानाद्यतनावत् क्रिया नानद्यतनवत् क्रियाप्रबन्ध नानद्यतनवत् क्रिया प्रबन्धसामीप्ययोः भविष्यति मर्यादवचने वरस्मिन् मर्यादावचने वरस्मिन् भविष्यति मर्यादावचने वरस्मिन् कालविभागे होरात्राणां परस्मिन् विभाषा लिङ्निमित्ते लुङ् क्रियातिपत्तौ भूते च सम्यक् अलं भगिनि अलं भवानी भगिनी आं भगिनी हरि ओम् हरि ओम् ओथाभ्योः गर्हायां कथमि लिङ् च गर्हायां लडपि जात्वोः क्षम्यताम् द्वयोः मिलितवती मेलनं जातम् एवं गर्हाया लडपि जात्वोः विभाषा कथमपि लिङ् च कथमि लिङ् च विभाषा कथमि लिङ् च किं वृत्ते लिङ् ऋतो अनवक्लुप्य मर्षयोर किं वृत्तेऽपि किङ्किलास्त्यर्थेषु लृट् जातुयदोर्लिङ् यत्रयोः गर्हायां च चित्रीकरणे च शेषे दृढयदौ उताप्यो समर्थयोर्लिङ् कामप्रवेदने कच्चिति संभावने लमिति चेत् सिद्धा प्रयोगे विभाषा धातौ संभावनवचे यदि तदेव संभावनावचने यदि हेतुमदोर्लिङ् इच्छाशेषु लिङ् लोटौ समानकर्तृकेषु तुमुन् लिङ् च इच्छार्थेभ्यो विभाषा वर्तमाने सम्यक् धन्यवादः अग्रे सुब्बराव महोदयः महोदय पठन्ति वा विधिनिमन्त्रणां 161 ओके विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्न प्रार्थनेषु लिङ्गौ लोट् च प्रैषाति सर्गप्राप्तकालेषु कृत्याश्च लिङ्चोर्धमौहूर्तिके स्मे लोट् अधीष्टे च कालसमयवेलासु तुमुन् लिङ् यदि हरिहे कृत्य तृचश्च आवश्यकाधमर्ण्ययोर्निः कृत्याश्च शकिलिङ् च आशिशिलिङ् लोटौ तिक्तौ च संज्ञायां महोदय how to pronounce it तिक्तौ च संज्ञायां ओके ना ओके माङ्लिङ् ओके
मांगिलुंग स्मोत्तरे लंग च उणादय उणादय इंगो निवास व्यध जपोर अपघन इच्चा अलश्च वोताप्योर विधिः षोडश सम्यक् इति पाणिनीय सूत्रपाठे तृतीयाध्याये तृतीयपादः। नमस्कारः। सम्यक्। अन्ये केऽपि पठन्ति वा? अनुराधा भगिनी। 121 इच्छा इत्यतः इच्छा 101 इच्छा अप्रत्ययात् गुरोच हलः गुरोश्च हलः षिद्भिदादिभ्योऽङ् षिद्भिदादिभ्योऽङ् चिन्ति पूजी कथि कुम्भि च कुम्भिचर्चश्च चिन्ति पूजि कथि कुम्भिचर्चश्च आतश्चोपसर्गे न्यासश्रन्थो युच् रोगाख्यायां नुल्व बहुलं संज्ञायां बहुलं संज्ञायां विभाषाख्यान परिप्रश्नायोर्यञ्च परिप्रश्नयोरिञ्च पर्यायार्हणोत्पत्तिषु नुच् आक्रोशेनय्यनि तदनन्तरम् कृत्यलुटो बहुलं नपुंसके भावेक्तः ल्युट् च कर्मणि च येन संस्पर्शात् कर्तुः शरीरसुखं करणाधिकरणयोश्च पुंसि संज्ञायाङ्घः प्रायेण गोचर संचर व्रह व्रज व्यजापणा निगमाश्च अवेस्त्रूस्त्रोर्घय हलश्च अध्यायन्यायो धन्यवादः। विजय महोदयः। जी अवेत्रिस्त्रोर्घ्य हलश्च अध्यायन्यायोद्यवसंहारश्च उदङ्कोनुदके एकवारं महोदय। उदङ्कोनुदके जालमानायाः खनोघ च ईषदुःसुषु कृच्छ्रार्थेषु खल कर्तृकर्मणोश्च भूक्रियो आतो युज् छन्दसि गत्यर्थेभ्यः अन्येभ्योऽपि दृश्यते वर्तमानसामीप्ये वर्तमानवद्वा आशंसायां भूतवच्च क्षिप्रवचने लिट् आशंसावचने लिङ् नानद्यतन्वत् क्रिया प्रबन्ध नानद्यतनवत् नानद्यतनवत् क्रिया प्रबन्ध सामीप्ययो भविष्यति मर्यादा वचने वस्मिन् कालविभागे चान्होरात्राणाम् कालविभागे चानहोरात्राणाम् परस्मिन् विभाषा लिङ् निमित्ते लिङ् क्रियातिपतौ भूते च लिङ् निमित्ते लिङ् क्रियातिपतौ
भूते च अलम् महोदय भूतापयो अलम् धन्यवाद। इदानीं सोनिया भगिनी। नमस्कारः। नमः। भूताभ्योः गर्हायां लङपि जात्वो डपि लडपि लणपि लडपि डकारः डकार लडपि जातोः विभाषा कथमि लिङ् च किं वृते लिङ् लृतौ किं वृत्ते लिटौ किं वृत्ते लिङ् लृतौ अनवक्लृप्त्यमर्षयोरकिं वृत्तेऽपि किं किलास्त्यर्थेषु लृत् जातु यदोर्लिङ् यच्च यत्रयोः गर्हायां च चित्रीकरणे च शेषे लृद यदौ उताप्यो समर्थयोर्लिङ् कामप्रवेदने कच्चिति संभावने लमिति चेत् सिद्धा प्रयोगे विभाषा धातौ संभावनवचने यदि हेतुमतोर्लिङ् इच्छार्थेषु लिङ् लोतौ समानकर्तृकेषु तुमुं लिङ् च इच्छार्थेभ्यो विभाषा वर्तमाने अलम् भगिनि अलम् धन्यवादः। धन्यवादाः। तर्हि अत्र अद्य समापयामः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीगुरुभ्यो नमः। अत्र समापयामः। राम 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 सर्वे।